नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। जन्मादस्य यदोऽन्वयातितरदच्चार्तेष्वभिघ्नस्वराट् तेने ब्रह्महृदाय आदिकवये मुह्यन्ति यत्सूरयः। तेजो वारिमृदां यदा विनिमयो यत्र सर्गो मृषा दाना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि। धर्मप्रोञ्चितकैतवोऽत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम्। श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यते कृतिभिः शुश्रूषुभिस्तक्षणात्। निगमकल्पतरोर्गलितं फलं शुकमुदामृतद्रवसंयुधं पिबद भागवतरसबालयं मुहुरगो रसिका भुवि भावुकाः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरककादर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदु तं सर्वबोधहृदयं मुनिमानतोऽस्मि। यस्वानुभावमखिल श्रुतिसागरमेघम् अध्यात्मदीपमतितीर्षतां तमोन्दं तं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनीनां। मूगं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुद तुस्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोऽपि नशितैः गायन्ति सामगाः। ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यादं न विदुःसुरासुरगणा देवाय तस्मै नमः। कोमलं कूजयन् वेणुं श्यामलोऽयं कुमारकः वेदवेद्यं परं ब्रह्म भासतां पुरतो मम। भूतैर्महद्भिर्या इमा पुरो विभुः निर्माय शेते यदुमुषु पुरुषः भुङ्क्ते गुणान् षोडश षोडशात्मकः सोऽलङ्कृशेष्ठ भगवान् भजांसि मे। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। श्रीहरे नमः श्रीहरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। अथ अष्टदशोऽध्यायः। मैत्रेय उवाच तदेव माकर्ण्य जलेशभाषितं महामनास्तद्विगणव्य दुर्मदः हरेर्विदित्वा गदिमङ्गनारदात् रसादलं निर्विवेशत्वरान्वितः ददर्श तत्राभिजितं दरादरं प्रोनीयमानावनिमग्रदं श्रया मुष्णं दमश्ना स्वचूरऋणश्रिया जहाससाहो वनगोचरो मृगः अहैनमेह्यञ्जमहीं विमुञ्जनो रसौकसां विश्वसृजेयमर्पिता न स्वस्ति यास्यस्य न याममेक्षदः सुराधमासादिदसूरगाराकृता त्वं समप्तरैरववाय किं मृदो यो मायया हन्त्यसुरान् परोक्षजित् त्वां योगमाया बलमल्पवृषं संस्थाप्य मूढप्रमृजे सुहृच्छुरासा त्वयि संस्ते गदया शिशीर्ष नस्त्यद्भुजच्छुदयोचये तुभ्यं बलिं हरन्त्यर्षयोचये च देवा स्वयं सर्वेण भविष्यन्त्यमूलाकां सदुद्यमानो रुदिरुक्ततोमरैः दंष्ट्राग्रगां ग्रामुपलक्ष्य भीतां तोदं मृशन् निरगादं भूमध्यात् ग्राहाहतः सकरेणुयर्यधेबकां तं निःसरन्दं सलिलादनुद्रुतो हिरण्यकेशो द्विरदं यथाक्षजः कराळदं श्रोषिनि निःश्वसनो ब्रवीत् गदत्रिह्रियां किन्द्वसदां विगर्हितम् सगामुद्दत्सात् सलिलस्य गोचरे विन्यस्य तस्याम ददास्त्वसत्त्वम् अभिष्टुतो विश्वसृजा प्रसूनैः आपूर्यमाणो विबुधैः पश्यतो रेखे परानुक्षदं तपनीयोपकल्पं महागदं काञ्चनचित्रदंशं मर्माण्यभीष्णं प्रदुदन्तं दुरुक्तैः प्रचण्डमन्यु प्रहसंस्तं बभाषे। श्रीभगवानुवाच सत्यं वयं भो वनगोचरा मृगा
युष्मद्विदान् मृगये ग्रामसिंहान् न मृत्युपाशै प्रतिमुक्तस्य वीर विगत्तनं तव गृह्णन्त्यभद्रा एते वयं नासहरारसौहसां गदह्रियो गदया द्रावितास्ते तिष्ठामखेदापि कदञ्जिबाजौ स्तेयं क्वयामो बलिनोत्पाद्य वैरं त्वं भद्रदानां किल यूदपादिपो खडस्वनो स्वस्तय आश्वनूहकां संस्थाप्य चास्मां प्रमृजाशुष्वकानां यः स्वां प्रतिज्ञां नादिपिपर्त्यस्यभ्यः मैत्रेयोवाच सोऽधिक्षिप्तो भगवदा प्रलब्धश्चरुषा भृशम् आजहारोल्बणं क्रोधं क्रीड्यमानो हिराडिव सृजन्नमर्षितश्वासान् मन्युप्रचलितेन्द्रियः आसाद्य तरसा दैत्यो गदयाभ्यहनन्नगिरिं भगवंस्तु गदावेगं विसृष्टं रिपुणो रसि अवक्नयत्तिरश्चीनो योगारूढ इवान्दकं पुनर्गदां स्वामादाय भ्रामयन्तमभीष्णशः अभ्यदावदति क्रुद्ध संरम्भादष्टमत्तच्छदम् ततश्च गदयाराधिं दक्षिणस्यां भ्रुवि प्रभुः आजज्ञे सदुस्तां सौम्यं गदया कोविदोहनत् एवं गदाभ्यां गुर्वीभ्यां हर्यक्षो हरिरेव च जगीषया सुसंरब्धात् अन्योन्यमम्बिजग्नदुः तयोः स्पर्धोऽस्ति गन्मदाहदाङ्गयोः शदास्रवक्राणविवृद्धमन्वयोः विचित्रमार्गां चरचोर्जिगीषयां बिभ्यादिलायामिव शुष्णिमूर्ध्यमृतकां दैत्यस्य यज्ञावयवस्य माया गृहीतभारा कदनोर्महात्मनः कौरव्यमह्यं दीक्षतोर्भिर्मदमर्दनं दिदृक्षुरागादिर्भिर्वृतस्वराड् आसन्नशौण्डीरभेदसाध्वसं कृतप्रतीकारमकार्यविक्रमं विलक्ष्य दैत्यं भगवान् सहस्रशीर्जगादनारायणमादिसूकरम् ब्रह्मोवाच एष ते देवदेवानाम् अक्रिमूलमुपेशयुषां विप्राणां सौरभेयीणां भूतानामप्यनागसाम् आगत्स्कृद्भयकृदृक्स्कृत् सन्मर्द्राद्रवरोऽसुरकाम् अन्वेषणप्रतिरधो लोगा नडति कण्डककां मैनं मायाविनं तृप्तं निरङ्कुश्य स्म सत्तमम् आक्रीडबालवद्देव यदा शीविषमुत्थितं न यावदेश वर्धेत स्वां वेलां प्राप्य दारुणः स्वां देवमायमास्थाय तावज्जह्यकम् अच्युतम् एषार्घोरतमा सन्ध्या लोकच्चम्बड्करी प्रभो उपसर्पति सर्वात्मन् सुराणां जयमावका अधुनैषाभिजिन्नाम योगो मौहुत्तिगो ह्यदात् शिवाय नस्त्वं सुहृदाम् आशु निस्तरदुस्तरं दृष्ट्या त्वां विहितं मृत्युम् अयमासादिदस स्वयं विक्रमैन्यं मृदे हत्वा लोकानादेहि शर्मणि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे हिरण्याक्षपदे अष्टादशोऽध्यायः श्रीहरे नमः श्रीहरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द